रामसखः क्वापि दिने कामद भगवन् गतो भवान् विपिनं सूनुभिरपि गोपानां धेनुभिरपि संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकमागमो वटं क्रीडन्ने तावत्तावकनिधनस्पृहयालुर्गोपमूर्तिरदयालुः दैत्यप्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यभिजानन्निव तेन समं निबद्धसौहार्दः वटनिकटे पटुपशुभव्याबद्धं द्वन्द्वयुद्धम् आरब्धाः गोपान् विभज्य तन्वन्ने सङ्गं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगतमन्वमन्यता भगवन्ने कल्पितविजेतृवहने समरे परयूतगं स्वदयिततरं श्रीदानाममदत्ताः पराजितो भक्तदासतां प्रतयन्ने एवं बहुषु विभूमन्ने बालेषु वहत्सु वाह्यमानेषु रामविजितः प्रलम्बो जहारतं दूरतो भवद्भीद्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे दैत्यस्वरूपमागादे यद्रूपात् स हि बलोऽपि चकितो भूते उच्चतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन्ने कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशाने श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोट्टानिकर भगवती अम्मये शरणं नारायण अखिलगुरो भगवन् नमस्ते।